चरकसंहिता निदानस्थानं षष्ठोऽध्यायः शोषनिदानम्। अथातः शोषनिदानं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। इह खलु चत्वारि शोषस्यायतनानि भवन्ति तद्यथा साहसं सन्धारणं क्षयो विषमाशनमिति। तत्र साहसं शोषस्यायतनमिति यदुक्तं तदनुव्याख्यास्यामः। यदा पुरुषो दुर्बलो हि सन् बलवता सह विगृह्णाति, अतिमहता वा धनुषा व्यायच्छति, जल्पति वा अपि अतिमात्रं वा भारमुद्वहति, अप्सु वा प्लवते चातिदूरम्, उत्सादनपदाघातने वा अतिप्रगाढमासेवते, अतिप्रकृष्टं वाध्वानं द्रुतमभिपतति, अभिहन्यते वा अन्यद्वा किञ्चिदेवं विधं विषममतिमात्रं वा व्यायामजातमारभते, तस्यातिमात्रेण कर्मणोरः क्षण्यते, तस्योरः क्षतमुपप्लवते वायुः। स तत्रावस्थितः श्लेष्माणमुरःस्थमुपसंगृह्य पित्तैः च दूषयन् विहरत्यूर्ध्वमधस्तीर्यक् च तस्य योऽंशः शरीरसन्धिनाविशति, तेनास्य जृम्भाङ्गमर्दो ज्वरश्चोपजायते। यस्त्वामाशयमभ्युपैति तेन रोगा भवन्ति, उरस्या अरोचकश्च यः कण्ठमभिप्रपद्यते, कण्ठस्तेनोध्वंस्यते, स्वरश्चावसीदति। यः प्राणवहानि स्रोतांस्यन्वेति, तेन श्वासः प्रतिश्यायश्च जायते। यः शिरस्यवतिष्ठते, शिरस्तेनोपहन्यते। ततः क्षणनाच्चैवोरसो विषमगतित्वाच्च वायोः कण्ठस्य चोद्ध्वंसनात् कासः सततमस्य संजायते। स कासप्रसङ्गादुरसिक्षते, शोणितं ष्ठीवति, शोणितागमनाच्च अस्य दौर्बल्यमुपजायते। एवमेते साहसप्रभवाः साहसिकमुपद्रवाः स्पृशन्ति। ततः स उपशोषणैरेतैरुपद्रवैरुपद्रुतः शनैरुपशुष्यति। तस्मात् पुरुषो मतिमान् बलमात्मनः समीक्ष्य तदनुरूपाणि कर्माण्यारभेत कर्तुं। बलसमाधानं हि शरीरं, शरीरमूलश्च पुरुष इति। भवति चात्र साहसं वर्जयेत् कर्म रक्षैजीवितमात्मनः, जीवन् हि पुरुषस्त्विष्टं कर्मणः फलमश्नुते। सन्धारणं शोषस्यायतनमिति यदुक्तं तदनुव्याख्यास्यामः। यदा पुरुषो राजसमीपे भर्तुः समीपे वा गुरोर्वा पादमूले द्यूतसभमन्यं वा सतां समाजं स्त्रीमध्यं वा समनुप्रविश्य यानैर्वाप्युच्चावचैरभियान् भयात् प्रसङ्गाद्ध्रीमत्वाद्घृणित्वाद्वा निरुणध्यागतान् वातमूत्रपुरीषवेगान्, तदा तस्य सन्धारणाद्वायुः प्रकोपमापद्यते। स प्रकुपितः पित्तश्लेष्माणौ समुदीर्योर्ध्वमधस्तीर्यक् च विहरति। ततश्चांशविशेषेण पूर्ववच्छरीरावयवविशेषं प्रविश्य शूलमुपजनयति। भिनत्ति पुरीषमुच्छोषयति वा, पार्श्वे चातिरुजति, अंसावमृद्गाति, कण्ठमुरश्चावधमति, शिरश्चोपहन्ति, कासं श्वासै ज्वरं स्वरभेदं प्रतिश्यायै चोपजनयति। ततः स उपशोषणैरेतैरुपद्रवैरुपद्रुतः शनैरुपशुष्यति। तस्मात् पुरुषो मतिमान् आत्मनः शारीरेष्वेव योगक्षेमकरेषु प्रयतेत विशेषेण। शरीरं ह्यस्य मूलं, शरीरमूलश्च पुरुषो भवति। भवति चात्र सर्वमन्यत् परित्यज्य शरीरमनुपालयेत्, तदभावे हि भावानां सर्वाभावः शरीरिणाम्। क्षयः शोषस्यायतनमिति यदुक्तं तदनुव्याख्यास्यामः। यदा पुरुषोऽतिमात्रं शोकचिन्तापरिगतहृदयो भवति, ईर्ष्योत्कण्ठाभयक्रोधादिभिर्वा समाविश्यते, कृशो वा सन्
रूक्षान्नपानसेवी भवति, दुर्बलप्रकृतिरनाहारोऽल्पाहारो वा भवति, तदा तस्य हृदयस्थायी रसः क्षयमुपैति। स तस्योपक्षयाच्छोषं प्राप्नोति, अप्रतीकाराच्चानुबध्यते यक्ष्मणा यथोपदेक्ष्यमाणरूपेण। यदा वा पुरुषोऽतिहर्षादतिप्रसक्तभावः स्त्रीष्वतिप्रसङ्गमारभते, तस्यातिमात्रप्रसङ्गाद्रेतः क्षयमेति। क्षयमपि चोपगच्छति रेतसि यदि मनः स्त्रीभ्यो नैवास्य निवर्तते, तस्य चातिप्रणीतसङ्कल्पस्य मैथुनमापद्यमानस्य न शुक्रं प्रवर्तते अतिमात्रोपक्षीणरेतस्त्वात्। तथास्य वायुर्व्यायच्छमानशरीरस्यैव धमनीरनुप्रविश्य शोणितवाहिनीस्ताभ्यः शोणितं प्रच्यावयति। तच्छुक्रक्षयादस्य पुनः शुक्रमार्गेण शोणितं प्रवर्तते वातानुसृतलिङ्गम्। अथास्य शुक्रक्षयाच्छोणितप्रवर्तनाच्च सन्धयः शिथिलीभवन्ति, रौक्ष्यमुपजायते, भूयः शरीरं दौर्बल्यमाविशति, वायुः प्रकोपमापद्यते। स प्रकुपितो वशिकं शरीरमनुसर्पन्नुदीर्य श्लेष्मपित्ते परिशोषयति मांसशोणिते, प्रच्यावयति श्लेष्मपित्ते, संरुजति पार्श्वे, अवमृद्गात्यंसौ कण्ठमुध्वंसति, शिरः श्लेष्माणमुपत्क्लेश्य प्रतिपूरयति श्लेष्मणा, सन्धींश्च प्रपीडयन् करोत्यङ्गमर्दमरोचकाविपाकौ च पित्तश्लेष्मोत्क्लेशात् प्रतिलोमगत्वाच्च वायुर्ज्वरङ्कासं श्वासं स्वरभेदं प्रतिश्यायै चोपजनयति। स कासप्रसङ्गादुरसिक्षते शोणितं ष्ठीवति, शोणितगमनाच्चास्य दौर्बल्यमुपजायते। ततः स उपशोषणैरेतैरुपद्रवैरुपद्रुतः शनैः शनैरुपशुष्यति। तस्मात् पुरुषो मतिमान् आत्मनः शरीरमनुरक्षैच्छुक्रमनुरक्षेत्। परा ह्येषा फलनिर्वृत्तिराहारस्य इति। भवति चात्र आहारस्य परन्धाम शुक्रं तद्रक्ष्यमात्मनः, क्षयो ह्यस्य बहून् रोगान् मरणं वा नियच्छति। विषमाशनं शोषस्यायतनमिति यदुक्तं तदनु व्याख्यास्यामः। यदा पुरुषः पानाशनभक्ष्यलेह्योपयोगान् प्रकृतिकरणसंयोगराशि देशकालोपयोगसंस्था उपशय विषमानासेवते, तदा तस्य तेभ्यो वातपित्तश्लेष्माणो वैषम्यमापद्यन्ते। ते विषमाः शरीरमनुसृत्य यदा स्रोतसामयनमुखानि प्रतिवार्यावतिष्ठन्ते, तदा जन्तुर्यद्यदाहारजातमाहरति तत्तदस्य मूत्रपुरीषमेवोपजायते। भूयिष्ठन्नान्यस्तथा शरीरधातुः। स पुरीषोपष्टम्भाद् वर्तयति, तस्माच्छुष्यतो विशेषेण पुरीषमनुरक्ष्यन् तथान्येषामतिकृशदुर्बलानां। तस्यानाप्यायमानस्य विषमाशनोपचिता दोषाः पृथक् पृथगुपद्रवैर्युञ्जतो भूयः शरीरमुपशोषयन्ति। तत्र वातः शूलमङ्गमर्दं कण्ठोध्वंसनं पार्श्वसंरुजनम् अंसावमर्दं स्वरभेदं प्रतिश्यायै चोपजनयति। पित्तै ज्वरमतिसारमन्तर्दाहै च। श्लेष्मा तु प्रतिश्यायं शिरसो गुरुत्वमरोचकं कासै च। स कासप्रसङ्गादुरसिक्षते शोणितं निष्ठीवति, शोणितगमनाच्चास्य दौर्बल्यमुपजायते। एवमेते विषमाशनोपचितास्त्रयो दोषा राजयक्ष्माणमभिनिर्वर्तयन्ति। स तैरुपशोषणैरुपद्रवैरुपद्रुतः शनैः शनैः शुष्यति। तस्मात् पुरुषो मतिमान् प्रकृतिकरणसंयोगराशि देशकालोपयोगसंस्था उपशयादविषममाहारमाहरेत्। भवति चात्र हिताशी स्यान् मिताशी स्यात् कालभोजी जितेन्द्रियः, पश्यन् रोगान् बहून् कष्टान् बुद्धिमान् विषमाशनात्। एतैश्चतुर्भिः शोषस्यायतनैरुपसेवितैर्
वातपित्तश्लेष्माणः प्रकोपमापद्यन्ते ते प्रकुपिता नानाविधैरुपद्रवैः शरीरमुपशोषयन्ति तं सर्वरोगाणां कष्टतमत्वाद् राजयक्ष्माणमाचक्षते भिषजः यस्माद्वा पूर्वमासीद् भगवतः सोमस्योडुराजस्य तस्माद् राजयक्ष्मेति तस्येमानि पूर्वरूपाणि भवन्ति तद्यथा प्रतिश्यायः क्षवथुरभीक्ष्णं श्लेष्मप्रसेकः मुखमाधुर्यम् अनन्नाभिलाषः अन्नकाले चायासः दोषदर्शनमदोषेष्वल्पदोषेषु वा भावेषु पात्रोदकान्नसूपापूपोपदंश परिवेशकेषु भुक्तवतश्चास्य रुल्लासः तथोल्लेखनमप्याहारस्यान्तरान्तरा मुखस्य पादयोश्च शोफः पाण्योश्चावेक्षणमत्यर्थम् अक्ष्णोः श्वेतावभासता चातिमात्रं बाह्वोश्च प्रमाणजिज्ञासा स्त्रीकामता निर्घृणित्वं बीभत्सदर्शनता चास्य काये स्वप्ने चाभीक्ष्णं दर्शनमनुदकानामुदकस्थानानां शून्यानाय च ग्रामनगरनिगमजनपदानां शुष्कदग्धभग्नानाय च वनानां कृकलासमयूरवानरशुकसर्पकाकोलूकादिभिः संस्पर्शनमधिरोहणै यानौ वा श्वोष्ट्रखरवराहैः केशास्थिभस्मतुषाङ्गारराशीनाय चाधिरोहणमिति शोषपूर्वरूपाणि भवन्ति अत ऊर्ध्वमेकादशरूपाणि तस्य भवन्ति तद्यथा शिरसः परिपूर्णत्वं कासः श्वासः स्वरभेदः श्लेष्मणश्छर्दनं शोणितष्ठीवनं पार्श्वसंरोचनम् अंसावमर्दः ज्वरः अतिसारः अरोचकश्चेति तत्रापरिक्षीणबलमांसशोणितो बलवानजातारिष्टः सर्वैरपि शोषलिङ्गैरुपद्रुतः साध्यो ज्ञेयः बलवानुपचितो हि सहत्वाद्व्याध्यौषधबलस्य कामं सुबहुलिङ्गोऽप्यल्पलिङ्ग एव मन्तव्यः दुर्बलं त्वतिक्षीणबलमांस शोणितमल्पलिङ्गमजातारिष्टमपि बहुलिङ्गै जातारिष्टै च विद्यात् असहत्वाद्व्याध्यौषधबलस्य तं परिवर्जयेत् क्षणेनैव हि प्रादुर्भवन्त्यरिष्टानि अनिमित्तश्चारिष्टप्रादुर्भाव इति तत्र श्लोकः समुत्थानै च लिङ्गै च यः शोषस्यावबुध्यते पूर्वरूपै च तत्त्वेन स राज्ञः कर्तुमर्हति इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते निदानस्थाने शोषनिदानं नाम षष्ठोऽध्यायः।